Namaskaram. My name is Ramesh Natarajan and you have reached GRD Iyers GuruCool Vidyalaya. Dear friends, we are an inclusive team and we especially encourage ladies to chant, as you will see today from the recitation of Sri Rudra. We are all celebrating Shravana Masam, which is a very holy month, and we have been celebrating with the recitation of Rudram on Mondays and Pradosham days. We have also been reciting Lalita Sahasranamam on Fridays. The Shravana Masam recitation of Rudram concludes today with a Rudrabhisekham to the recitation of Rudram and Chamakam. Dear friends, we have today select chanters who have qualified in this year's training of Sri Rudram and they have passed with flying colors. I'll now be introducing them one by one. Just give me a second. Yes, I think I have you all on screen. I'm going to put it on speaker view so that when you speak, you come up. Please speak up only when your name is announced, okay? When you're spotlighted. So the first recitation of the opening prayers is going to be by Naga Rishita. Can you please speak up? Namaskaram Guruji. My name is Naga Rishita and I live in Bangalore, India. I have been associated with GuruCool since 2020. I'm looking forward for the chant. Yes, Naga Rishita, I have been waiting also very excitedly to listen to your chant today because you have done excellently in the audios that I have heard so far. So I'm looking forward to the full chant, okay? Thank you so much. The second recitation, Naga Rishita is not only going to be reciting Rudram, prior to that she's going to be reciting the opening prayers as well as Laghunyasam, followed by the first recitation of Rudram. Then it's going to be, second recitation is going to be by Sunita Manyam. Namaskaram Ayya and everyone. My name is Sunita Manyam and I'm from Atlanta, Georgia. And I have been with GuruCool since 2019. And this is my fortune to chant the Rudram today. Namaste. Excellent. One thing about you, Sunita, is that you have totally overhauled your Rudram from the Ati Rudram that I heard you last in 2019, was it? Yeah, May 2019. And it is not an easy job, but you have done spectacularly well. So well done. And also to your mentor Sri Vidya, who has done a great job with you, and also to Raviji. Well done, Sunita. Thank you. The third recitation is going to be by Lakshmi Kavya. Namaste Guruji. My name is Lakshmi Kavya and I have been with GuruCool since 2020. And I feel very fortunate to be a part of GuruCool and getting a chance to show whatever I have learned from Guruji. Thank you, Guruji. Thank you, Lakshmi. You have done very, very well. So looking forward to listening to you again today. The fourth recitation is going to be by Meena Giri. Namaskaram, sir. Namaskaram to all. My name is Veena Giri. I live in Singapore and I am a member of GuruCool Vidyalaya since December 2018. Excellent, Veena Giri. You have learned Devi Mahatmyam, Lalita Sahasranamam, and also Rudram. So this combination is a rarity to know it well. Everybody knows, but the question is how well do you know it? So you know it very well. Similarly, there are other ladies who have learned it very well. So all of you are precious gems as far as I am concerned for not only GuruCool but for the entire world. Thank you, Meena Giri. Thank you, sir. Thank you, sir. It's all because of your YouTube videos. Thank you. Thank you it's your hard work too. So well done, well done. And we're going to wind up with Chamakam at the end, and that is will be done by Hemaji. Namaskaram, Guruji.
I'm Hema Krishnamurthy. I'm from California. I've been learning through Gurukul since last year, and my daughter is also learning Rudram. So need your blessings for today's chanting. Excellent. Himaji, I was a little taken aback when I heard your recitation. It was very good. Taken aback in the sense pleasantly taken aback. And I was also a little bit astonished to see the good marks that you got on Mahanyasam. So I was very excited. Not many people learn Mahanyasam. So when I see especially a lady learning Mahanyasam, then I encourage it. So I'm really looking forward to your recitation of Mahanyasam also in the future. Thank you, Guruji. Thank you. Okay, now I go back to the gallery view. So, dear friends, we are also doing Rudrabhisekham today. So, I will be commencing off, and I will perform the preliminary pujas, etc. And after that, I will indicate to Nagarishita when she has to commence her recitation. All the people, all the members who are performing the Abhishekam, you should perform Abhishekam as soon as the recitation of Rudram starts from Om Namo Bhagavate Rudraya. There are going to be 4 recitations. So however much you want to perform Abhishekam, you can perform. At the end of it, when Chamakam starts, you have to start doing the getting the Shivalingam dressed up for the Archana. And after the Archana, Dhupam, Deepam, Naivedyam, etc. will be done. And then we will conclude the Abhishekam. Okay. Thank you so much. So let's start. First, all of you wipe your hands with a drop of water, Achamanam. And then take a drop of water to drink. Om Achyuta Yanamaha. Om Ananta Yanamaha. Om Govinda Yanamaha. Wash your hands. Keshava, Narayana, Madhava, Govinda, Vishnuho, Madhusudana, Trivikrama, Vamana, Sridhara, Rishikesha, Padmanabha, Damodara. Tap your foreheads for Shuklam Vardhanam Vishnum. Shuklam Vardharam Vishnum Jashivaranam Chaturbhujam Prasannavadanam Dhyayet Sarva Vighnopashantaye. Gurur Brahma, Gurur Vishnur, Gurur Devo Maheshwaraha, Guru Sakshat Parabrahma Tasmai Shri Gurave Namaha. Perform pranayamam. Om Bhuh, Om Bhuvaha, Om Suvaha, Om Mahaha, Om Janaha, Om Tabaha, Om Satyam, Om Datsaviturvare Enyam Bhargo Devasya Dhimahi, Dhiyo Yo Na Prachodayat, Om Apo Jyotirasomritam Brahma Bhur Bhuvaswarapo Om. Perform Asana Puja. Touch the top of your head. Prithivya Meru Prishta Rishihi. No Sutalan Chandaha. Heart Kurmo Devata. Namaskara Mudra. Prithvi Tvaya Dhrita Loka Devi Tvam Vishnuna Dhrita. Tvanjadharayaman Devi Pavitrang Chasanam Kuru. Ring the bell, please. Om Agamarthantu Devanang Gamanarthantu Rakshasam Ghantaravam Karamyado Devatahvana Lanchanam. Om. Perform a short sankalpam. Take some akshada, flower petals in your hand. Keep it like this on top of your right thigh. And repeat. Those are performing Abhishekam Puja today. Mamopata Samasta Durita Kshayadvara Shri Parameshwara Prityartham Dharmartha Kama Moksha Chaturvidha Phalapurushartha Siddhyartham Shri Rudrabhisekham Evam Aradhanam Karishye. And then keep it to your north side, which is normally to your left. And then wash your hands with a drop of water. Apopaspishya.
Now, if you have this separate Panchapatram, that is for the for Lord Shiva, and you have your own personal Panchapatram. If you also have a Kalasham in which you have kept water for Abhishekam, whatever I'm trying to, whatever I say now, you can do the small puja to your either the separate Panchapatram or to the Kalasham of water that you have for the puja. So apply Chandan Kumkumam to your silver Panchapatram or to the Kalasham that you have. Offer some akshatas and flower petal inside. Om Gange Jayumane Chaiva Godavari Saraswati Narmade Sindhu Kaveri Jalesmin Sannidhim Kuru. Om Ganga Yai Namaha, Om Yamuna Yai Namaha, Om Godavari Yai Namaha, Om Saraswati Yai Namaha, Om Narmada Yai Namaha, Om Sindhave Namaha, Om Kaveri Yai Namaha. Take some water from that in the spoon and then sprinkle on all the puja items and on yourself. Om Deho Devalaya Prokto Jivo Devas Sanatanaha Taje Dagnan Nirmalyam Soham Bhavena Pujayet. Once you have sprinkled, you have purified yourself as well as all the items that are to be used for the puja, because you have invoked all the Pavitra Nadis or all the Punya Nadis into the Kalasham itself. Now do the Pitha Puja, that is puja to the place where the Shivalingam is kept. Start offering akshatas or flower petals. Om Sakala Gunatma Shakti Yuktaja Yoga Pithatmane Namaha, Adhara Shakti Namaha, Mola Prakriti Namaha, Adi Varaha Yanamaha, Adi Kurma Yanamaha, Ananta Yanamaha, Prithivya Namaha, Adityadi Navagraha Devatabhyo Namo Namaha, Dashadikpalaka Devatabhyo Namo Namaha. This puja to the Pitham is done. Now we have to do the Avahanam of Lord Shiva in the Shivalingam. There are any number of mantras you can chant, either for the 11 Rudras or for the 5 Rudras, or just simply the Dhyana Slokam for Lord Shiva also, either the Vedic one or the Shloka one. Today we are going to invoke the Pancha Rudras. So take some flowers in your hands. Om Asmin Linge Sri Sadhyo Jata Rudran Dhyayami Adadhyanam Sadhyo Jatam Prabadhyami Sadhyo Jata Yavai Namo Namaha Bhave Bhave Nati Bhave Bhavasvama Bhavot Bhavaya Namaha Sadhyo Jata Rudran Dhyayami Avahayami. Offer on the Shivalingam. Take some flowers again. Asmin Linge Sri Aghora Rudran Dhyayami Adadhyanam. Om Aghore Ebhyo Daghore Ebhyo Ghora Ghora Tarebhya Sarve Ebhya Sarva Sharve Ebhyo Namaste Astu Rudra Rupebhya Aghora Rudran Dhyayami Avahayami. Offer on the Shivalingam. Take some petals again. Asmin Linge Sri Tatpurusha Rudran Dhyayami Atadhyanam Tatpurushaya Vidmahe Mahadevaya Dhimahi Tanno Rudrah Prachodayat. Tatpurusha Rudran Dhyayami Avahayami. Offer the flowers. Take some flowers again. Asmin Kalasha Asmin Linge Vamadeva Rudram. Asmin Linge Vamadeva Rudran Dhyayami Adadhyanam. Vamadeva Yanamo Jetha Yanama Sretha Yanamo Rudra Yanam Hakkala Yanam Hakkala Vikarana Yanamo Bala Vikarana Yanamo Bala Pramathana Yanam Sarva Bhuta Damana Yanamo Manonmana Yanamaha. Vamadeva Rudran Dhyayami Avahayami. Take some flowers again. Asmin Linge Sri Ishana Rudran Dhyayami Adadhyanam. Ishana Sarva Vidhyanam Ishvara Sarva Bhutanam Brahmadhipatir Brahmanodhipatir Brahma Shivo Me Astu Sada Shivo.
ईशान रुद्रं ध्यायामि आवाहयामि. Offer the panchopacharam. Lam prathivyatmane gandham kalpayami. Ham akashatmane pushpam kalpayami. Yam vaivatmane dhupam kalpayami. Ram agneyatmane deepam kalpayami. Vam amrutatmane amrutam kalpayami. Sam sarvatmane samastopacharan samarpayami. Recite Om 15 times to perform the 15 samskaras. Om, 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 Om. Now, the Avahanam has been done. The Pancharudras have been invited into the Shivalingam. Before we perform Shiva Puja, we have to become Lord Shiva. The rule is very simple. For any puja, we have to become that deity. The deity, the god, the mantra are no different. The mantra is a god, the god is a mantra. So first we have to invoke the deity in our body. So we have to become Lord Shiva by invoking Lord Shiva in our body. This is done through Nyasam. That is why Nyasam is so important. So that is why now Lagunyasam will be commenced by Nagarishita, and she will commence with the opening prayers as well as Lagunyasam and continue with the first Rudram. When she continues with Rudram, please all of you commence your Rudrabhisekham. Okay? Om Ganana Tva Ganapatigum Havamahe Kavim Kavenamupamashravastamam Jyeshtarajam Brahmanam Brahmanaspata Anashranvannotibhis Sedasadanam. Om Shri Mahaganadhipataye Namaha. Prano Devi Saraswati Vajebhirvajinivati Bhinama Vitriyavatu Vagdevyai Namaha. Shri Gurubhyo Namaha. Harihi Om. Atha Lagunyasam. Om Athatmanam Shivatmanam Shri Rudrarupam Dhyayet Shuddhaspatika Sankasham Trinetram Panchavaktakam Gangadharan Dashabhujan Sarvabharana Bhushitam Nilagrivam Shashankankan Nagayajñopavitinam Vyaghra-charmottariyam cha varenyam-abhayapradam Kamandal-vaksha-sutranam dharinam shulapaninam Jwalantam pingala-jata-shikha-madhyodadarinam Vrishaskandha-samarudam Uma-dehartadharinam Amrutena-plutam shantam divya-bhoga-samanvitam Digdevata samayuktam surasura namaskritam Nityam cha shashvatam shuddham dhruvam aksharam avyayam Sarvavyapinam ishanam rudram vaivishwarupinam Yevam dhyatva dvijas samyak tato yajanam-arabhet Athato rudrasnanarchanabhisheka vidhim vya-akyasyamaha Aditayeva tirthe snatva udetya suchihi prayato brahmachari shuklavasa devabhimukastitva atmani devata sthapayet Prajanane brahma tishtatu padayor vishnustishtayu hastayor harastishtatu bahor indrastishtatu Jathare agnistishtatu hridaye shivastishtatu kanthe vasavastishtantu vaktre saraswati tishtatu Nasikaryor vayustishtatu nayanayos chandradityo tishthetam Karnayor Ashwinau tishthetam lalate rudrastishtantu
मूर्ध्न्यादित्यास्तिष्ठन्तु शिरसि महादेवस्तिष्ठतु शिखायां वामदेवस्तिष्ठतु पृष्ठे पिनाकी तिष्ठतु पुरतः शूले तिष्ठतु पार्श्वयोः शिवा शङ्करौ तिष्ठेताम् सर्वतो वायुस्तिष्ठतु ततो बहिः सर्वतोऽग्निर्ज्वालामाला परिवृतस्तिष्ठतु सर्वेष्वङ्गेषु सर्वा देवता यथा स्थानं तिष्ठन्तु मां रक्षन्तु यजमानं रक्षन्तु सर्वान् महाजनानां रक्षन्तु अग्निर्मे वाचि श्रितः वाग्हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि वायुर्मे प्राणे श्रितः प्राणो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि सूर्यो मे चक्षुषि श्रितः चक्षुर्हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि चन्द्रमा मे मनसि श्रितः मनो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि दिशो मे श्रोत्रे श्रिताः श्रोत्रगुं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि आपो मे रेतसि श्रिताः रेतो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि पृथिवी मे शरीरे श्रिता शरीरगुं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि ओषधिवनस्पतयो मे लोमसु श्रिताः लोमानि हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि इन्द्रो मे बले श्रितः बलगुं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि पर्जन्यो मे मूर्ध्नि श्रितः मूर्धा हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि ईशानो मे मन्यौ श्रितः मन्युर्हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि आत्मा आत्मनि श्रितः आत्मा हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि पुनर्म आत्मा पुनरायुरागात् पुनः प्राणः पुनराकूतमागात् वैश्वानरो रश्मिभिर्वावृधानः अन्तस्तिष्ठत्वमृतस्य गोपाः ॐ अस्य श्रीरुद्राध्याय प्रश्नमहामन्त्रस्य अघोर ऋषिः अनुष्ठुप् छन्दः संकर्षणमूर्तिस्वरूपो योऽसावादित्यः परमपुरुषः स एष रुद्रो देवता नमः शिवायेति बीजं शिवतरायेति शक्तिः महादेवायेति कीलकं श्रीसाम्ब सदाशिवप्रसाद सिद्ध्यर्थे जपे विनियोगः ॐ अग्निहोत्रात्मने अंगुष्टाभ्यां नमः दर्शपूर्णमासात्मने तर्जनीभ्यां नमः चातुर्मास्यात्मने मध्यमाभ्यां नमः निरूढपशुबन्धात्मने अनामिकाभ्यां नमः ज्योतिष्ठोमात्मने कनिष्ठिकाभ्यां नमः सर्वक्रत्वात्मने करतलकरपृष्ठाभ्यां नमः अग्निहोत्रात्मने हृदयाय नमः दर्शपूर्णमासात्मने शिरसे स्वाहा चातुर्मास्यात्मने शिखायै वषट् निरूढपशुबन्धात्मने कवचाय हुम् ज्योतिष्ठोमात्मने नेत्रत्रयाय वौषट् सर्वक्रत्वात्मने अस्त्राय फट् भूर्भुवस्वरोमिति दिग्बन्धः ध्यानम्
आपातालनभस्थलान्तभुवनब्रह्माण्डमाविस्फुरत् ज्योतिस्फाटिकलिङ्गमौलिविलसत्पूर्णेन्दुवान्तामृतैः अस्तोकाप्लुतमेकमीशमनिशन् रुद्रानुवाकाञ्जपन् ध्यायेद्दीप्सितसिद्धये ध्रुवपदं विप्रोभिषिञ्चेच्छिवम् ब्रह्माण्डव्याप्तदेहाभसितहिमरुचा भासमाना भुजङ्गैः कण्ठे कालाः कपर्ता कलितशशिकलाश्चण्डकोदण्डहस्ताः द्रक्षारुद्राक्षमालाः प्रकटितविभवाः शाम्भवा मूर्तिभेदाः रुद्रा श्रीरुद्रसूक्तप्रकटितविभवा नः प्रयच्छन्तु सौख्यम् ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन् नूतिभिः सीदसादनम् ॐ श्रीमहागणाधिपतये नमः चञ्च मे मयश्च मे प्रियञ्च मे नु कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सूश्च मे प्रसूश्च मे सीरञ्च मे लयश्च मरुतञ्च मे मृतञ्च मे यक्ष्मञ्च मे नामयच्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे न मित्रञ्च मे भयञ्च मे सुगञ्च मे शयनञ्च मे सूषा च मे सुदिनञ्च मे ॐ शान्ति शान्ति शान्तिः ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यव उतोत इषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुत ते नमः यात इषुः शिवतमा शिवं बभूवते धनुः शिवा शरव्या यातवतया नो रुद्रमृडय याते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तनुवाशन्तमया गिरिशन्ताभिचाकशीः यामिषुङ्गिरिशन्तहस्ते बिभर्ष्यस्तवे शिवाङ्गिरित्रतां कुर्माहि गुंसेः पुरुषं जगत् शिवेन वचसा त्वा गिरिशाच्छावदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत् अद्य वोचदधि वक्ता प्रथमो दैव्योऽभिषक् अहीगिश्च सर्वा आञ्जम्भयन् सर्वा आश्च यातु धान्यः असौ यस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः एचेमागुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैशागुं हेड ईमहे असव्यो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नुदहार्यः उतैनो विश्वा भूतानि सधृष्टो मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अथो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वमुभयोरार्त्नियोर्ज्यां याश्च ते हस्त इषवः पराता भगवो वप अवदत्य धनुस्त्वगुं सहस्राक्षशते शुधे निशीर्य शल्यानां मुखा शिवो नः सुमना भव विज्यन्दनुः कपर्दिनो विशल्यो बाणवागुम् उत अनेशन्नस्येषव आभुरस्य निषङ्गतिः याते हेतिर्मेढुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज नमस्ते अस्त्वायुधाय नातताय धृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् रनक्तु विश्वतः अथो य इषुधिस्तवारे अस्मन्निधेहितम् शम्भवे नमः
नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकालाग्निकालाय कालाग्नि रुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः स्वस्पिञ्जराय त्विषीमते पथीनां पतये नमो नमो बभ्लुषाय विव्याधिने नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तथा विनेक्षेत्राणां पतये नमो नमः सूदाय हन्त्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नम उच्चैर्घोषाय क्रन्दयते पप्तीनां पतये नमो नमः कृत्स्नवीताय धावते सत्त्वनां पतये नमः नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिने स्तेनानां पतये नमो नमो निषङ्गिण इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्तायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः श्रीकाविभ्यो जिघागुंसद्भ्यो मुष्णतां पतये नमो नमोऽसिमद्भ्यो नक्तञ्चरद्भ्यः प्रकृन्तानां पतये नमो नम उष्णेषिणे गिरिचराय कुलुञ्चानां पतये नमो नम इषुमद्भ्यो धन्वाविभ्यश्च वो नमो नम आतन्वाने भ्यः प्रतिदधानेभ्यश्च वो नमो नम आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नम आसीनेभ्यः शयानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो श्वपतिभ्यश्च वो नमः नम आव्याधिनीभ्यो विविध्यन्तेभ्यश्च वो नमो नम उगणाभ्यस्तृगुं हतेभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रभ्यः संग्रहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्ठेभ्यो निषादेभ्यश्च वो नमो नम इषुकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमो मृगयभ्यश्वनिभ्यश्च वो नमो नमः श्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्ठाय च नमो मेढुष्टमाय च शुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वरुषीयसे च नमो वृद्धाय च संवृध्वने च नमो
अग्र्याय च प्रथमाय च नम आशवे चाजिराय च नमः शीघ्रियाय च शीभ्याय च नम ऊर्म्याय चावस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो जघन्याय च बुद्ध्नियाय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय च वसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च आशुरथाय च नमः शूराय च वभिन्दते च नमो वर्मिणे च वरूधिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे च श्रुतिमते च नमस्तीक्ष्णे शवे च युधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सोद्याय च सरस्याय च नमो नाध्याय च वैशन्ताय च नमः कोप्याय च वट्याय च नमो वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नम ईध्र्याय च तप्याय च नमो वाप्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च नमयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तेऽर्ध्याय च कोल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च लाध्याय च नमः षष्ठ्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च नम इरण्याय च प्रपथ्याय च नमः किगुंशिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमस्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्टाय च नमो हृदयाय च निवेश्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरिद्याय च नमो लोप्याय च लप्याय च नमः ऊर्व्याय च सूर्म्याय च नमः पर्ण्याय च पर्णशत्याय च नमो पगुरमाणाय चाभिघ्नते च नमः आक्षिदते च प्रक्षिदते च नमो वह्किरिकेभ्यो देवानागुं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नम आनिर्हतेभ्यो नम आमीवत्केभ्यः द्रापे अन्धसस्पते दरिद्रन्नीललोहिता येषां पुरुषाणामेषां पशूनां भेर्मा रोमो येषां किञ्चनाममते या ते रुद्रशिवा तनुः शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी तया नो मृडजीवसे इमागुं रुद्राय तवसे कपर्दिने क्षयद्वीराय प्रभरामहे मतिम् यथा नश्यमसद्विपते चतुष्पते विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रोदनो मयस्कृधि क्षयद्वीराय नमसा विधेमते
यच्छञ्चयोश्च मनुराय च पिता तदश्याम तव रुद्रप्रणीतौ मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितम् मानो वधेः पितरं मोत मातरं प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोके तनये मान आयुषिमानो गोषुमानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो वधीर्हविष्मन्तो नमसा विधेमते आरात्ते गोघ्न उत पूरुषघ्ने क्षयद्वीराय सुम्नमस्मेते अस्तु रक्षा च नो अधि च देव ब्रूह्यधा च नः शर्म यच्छद्विबर्हाः स्तुहि श्रुतं गर्त सदैयुवानं मृगन्न भीममुपहत्नुमुग्रम् मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निव पन्तु सेनाः परिणो रुद्रस्य हेतिर्वृनक्तु परित्वेषस्य दुर्मतिरघायोः अवस्थिरा मघवद्भ्यस्तनुष्वमेध्वस्तोकायतनयाय मृडय मीढुष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृत्यं वसान आचर पिनाकं बिभ्रतागहि विकिरित विलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतयोऽन्यमस्मन्निव पन्तु ताः सहस्राणि सहस्रधा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीनामुखाकृधि सहस्राणि सहस्रशो ये रुद्रा अधिभूम्याम् तेषागुं सहस्रयो जने वधन्वानि तन्मसि अस्मिन् महत्यर्णवे एन्तरिक्षे भवा अधि नीलग्रीवाश्चितिकण्ठा शर्वा अधः क्षमाचराः नीलग्रीवाश्चितिकण्ठादिवगुं रुद्रा उपश्रिताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासः कपर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनान् ये पथां पथिरक्षय ऐलभृदा यव्युधः ये तीर्थानि प्रचरन्ति श्रिकावन्तो निषङ्गिणः य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषागुं सहस्रयो जने वधन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यां ये एन्तरिक्षे ये दिवि येषामन्नौ वात वर्षमिषवस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोधीचीर्दशोध्वास्तेभ्यो नमस्ते नो मृडयन्तु ते यन्ध्विष्मो यश्च नो द्वेष्टितं वोजम्भे दधामि त्र्यम्बकै यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नव्यो अप्सुय ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तमुष्टु हि यस्विषु सुधन्वायो विश्वस्य क्षयति भेषजस्य यक्ष्वा महेशौ मनसाय रुद्रन्नमोभिर्देवमसुरन्दुवस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषजो यगुं शिवाभिमर्शनः ये ते सहस्रमयुतं पाशामृत्यो मर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वानवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा
ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि प्राणानां ग्रन्थिरसि रुद्रो मा विशान्तकः तेनान्नेन आप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदा शिवो ॐ शान्ति शान्ति शान्तिः। ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यव उतोत इषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुत तेन यात इषु शिवतमा शिवं बभूव ते धनुः शिवा शरव्या यातवतया नो रुद्रमृडया याते रुद्र शिवा तनूरघोरा पापकाशिनी तयनस्तनुभाषन्तमया गिरिशन्ताभिचाकशीः यामि शृङ्गिरिशन्त हस्ते बिभर्षस्तवे शिवाङ्गिरित्रतां कुरु माहि गुंसिः पुरुषं जगत् शिवेन वचसा त्वा गिरिशाच्छावदामसि सर्वमिज्जगदयक्ष्मगं सुमना असत् अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषक् अहीकिश्च सर्वा आञ्जम्भयन् सर्वा आश्च यातु धान्यः असौ यस्ताम्रो अरुण उपभृत्सु मङ्गला ये चेमागुं रुद्रा अभितो दिक्षु श्रिता सहस्रशो वैशागुं हेडईमहे असौ यो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नुदहार्य उतैनं विश्वा भूतानि सदृष्टो मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अथो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः अमुञ्च धन्वनस्त्वमुभयोरार्तियोर्ज्यां याश्च ते हस्त इशाराता भगवो वपाम् अवतत्यदनुस्वगुं सहस्राक्षशतेषु ते निशीर्य शल्यानां मुखा शिवो नः सुमना भवा विज्जन्दनुः कपर्दिनो विशल्यो बाणवागुम् उता अनेशन्नस्येषव आभुरस्य निश याते हेतिर्मेडुष्टं हस्ते बभूव ते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज नमस्ते अस्त्वायुधाय नातताय दृष्णवे उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मा अस्मन्निधे हितं शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय त्विषीमते पथीनां पतये नमो नमो बभ्रुषाय व्याधिने नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्येत्यै जगतां पतये नमो रुद्राय तथा विनेक्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो
वनस्पतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवृताय औषधीनां पतये नमो नमः उच्चैर्घोराय क्रन्दयते पत्तीनां पतये नमो नमः कृत्स्नवीताय धावते सतां पतये नमः नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिणे स्तेनानां पतये नमो नमो निषङ्गिण इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते यूनां पतये नमो नमो निचेरवे परिचराय न्यानां पतये नमो नमः सृकाविभ्यो जिगागं सद्भ्यो मुष्णतां पतये नमो नमो सिमद्भ्यो नक्तञ्चरद्भ्यः प्रकृन्तानां पतये नमो नमः उष्णीषिणे गिरिचराय कुलुञ्चानां पतये नमो नमः इषुमद्भ्यो तन्वाविभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीने श्यानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः तिष्ठद्भ्यो दावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नम आव्याधिनीभ्यो विविध्यन्तीभ्यश्च वो नमो नम उगणाभ्यस्त्रुहतीभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः संग्रहीतृभ्यश्च वो नमो नमः तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मरेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषुकृद्भ्यो दन्वकृद्भ्यश्च वो नमो नमो मृगयुभ्यश्वनिभ्यश्च वो नमो नमः श्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्टाय च नमो नीढष्टमाय चेषुमते च नमो ह्रस्वाय च वामन्य च नमो बृहते च वरुषीयसे च नमो वृद्धाय च संवृध्वने च नमो अग्र्याय च प्रथमाय च नमः आशवे चाजिराय च नमः शीघ्रियाय च शीभ्याय च नमः ऊर्म्याय चावस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो जघन्याय च बुद्ध्याय च नमः सौभ्याय च प्रतिसर्याय च क्षेम्य च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय च वसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय चाशुरताय च नमः सुराय च
बिन्दते च नमो वर्मिणे च वरुतिने च नमो बिल्बिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे चेषुमते च नमस्तीक्ष्णे शवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईद्रियाय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमः ताम्राय च रुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेभ्यो नमः ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च लाद्याय च नमः षष्प्याय च फेन्याय च नमः सिकत्याय च पाक्याय नम इरिण्याय प्रपथ्याय च नमः किगुंशिलाय च क्षयणाय च नमः कपर्दिने च पुस्तये च नमो गोष्ठ्याय तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेश्याय नमः फागुं सव्याय च रजस्याय च नमः शुष्ट्याय च हरित्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सूर्व्याय च नमः पर्ण्याय च पर्णशत्याय च नमो पगुरमाणाय चाभिघ्नते च नमः आखिदते च प्रखिदते च नमो वः किरिकेभ्यो देवानागं हृदयेभ्यो नमो विक्षीकेभ्यो नमो विचिन्वकेभ्यो नमः आर्हतेभ्यो नमः आमि वत्केभ्यः द्रापे अन्धसस्पते दरिद्रन्नीललोहिता येषां पुरुषाणामेषां पशूनामाहेर्मारोमो येषां किञ्चनाममत् या ते रुद्र शिवा तनो शिवा विश्वाह भेषजि शिवा रुद्रस्य भेषजि तया नो मृड जीवसे मागं रुद्राय तवसे कपर्तिने क्षयद्वीराय प्रभराय मतिं यथा न शमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरं मृडानो रुद्रो तनो मयस्कृति क्षयद्वीराय नमसा विधेमते यच्छञ्चयोश्च मनुराय जे पिता तदश्याम तव रुद्र प्रणीतौ मानो महान्तमुत्मानो अर्भकान उक्षन्तमुतमान उक्षितं मानो वैः पितरं मोत मातरं प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोके तनये मान आयुषि मानो गोषु मानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो वदेर्हविष्मन्तो नमसा विधेमते आराते गोघ्न उत पूरुषघ्ने क्षयद्वीराय सुम्नमस्मेते अस्तु रक्षा च नो अधिच
प्रूह्यता च नः शर्म यद्विबर्हाः स्तोहि श्रुतं कर्त सदयुवानं न भीममुपहत्नुमुग्रं मृडाजत्रे रुद्रस्तवानो अन्यन्ते अस्मन्निवपन्तु सेनाः परिणो रुद्रस्य हेतिर्पृणक्तु परित्वेषस्य दुर्मतिरघायोः अनुष्वमेढ्वस्तोकायतनयाय मृडयां मेढष्टमशिवतम शिवो नः सुमना भवाम् परमे वृक्ष आयुधन्निताय कृत्तिं वसान आचर पिनाकं बिभ्रदागहि विकिरित विलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगं हेतयोन्यमस्मन्निवपन्तु ताः सहस्राणि सहस्रदा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीनामुखाकृति सहस्राणि सहस्रशो ये रुद्रा अधिभूम्याम् तेषागुं सहस्रयोजने वधन्वानि तन्मसि अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधि नीलग्रीवाश्रितिकण्ठा शर्वा अधः क्षमाचराः नीलग्रीवाश्रितिकण्ठादिवगुं रुद्रा उपश्रिताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिकासः कपर्दिनः ये अन्नेषु विविध्यन्ति पात्रेषु पिबतो जनान् ये पथां पतिरक्षय ऐलभृदायव्युदः ये तीर्थानि प्रचरन्ति सृकावन्तो निषङ्गिणः य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषागुं सहस्रयोजने वदन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यां ये एन्तरिक्षे ये दिवि येषामन्नं वातो वर्षमिषवस्तेभ्यो दश प्राचेर्दश दक्षिणा दश प्रतीचेर्दशोति चेर्दशोर्ध्वास्तेभ्यो नमस्ते नो मृडयन्तु ते यन्त्विष्मो यश्च नो त्वे तं वोजम्भे दधामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्षमामृतात् यो रुद्रो अग्नौ यो अप्स्य ओषधीषु यो रुद्रो विश्वभुवना विवेश तस्मै रुद्राय नमो अस्तु तमुष्टु हि यस्विषुः सुधायो विश्वस्य क्षयति भेषजस्य यक्ष्वा महेशौ ओ मनसाय रुद्रन्नमो देवमसुरन्दुवस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे एषजो यगुं शिवाभिमर्शनः एते सहस्रमयुतं पाशा मृत्यो मर्त्याय हन्तवे तान् यस्य मायया सर्वान् वयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि प्राणानां ग्रन्थिरसि रुद्रो मा विशान्तकः तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदाशिवो ॐ शान्ति शान्ति शान्तिः। ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यव उतोत इषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः यात इषु शिवतमा शिवं बभूवते धनुः शिवा शरव्या यात पतयानो रुद्रमृडया
या ते रुद्र शिवा तनूरघोरा पापकाशिनी तया नस्तनुभाषं तमया गिरिशं ताभिचाकशीः यामिषं गिरिशं तहस्ते बिभर्षस्तवे शिवाङ्गिरित्रतां कुरु माहि कंसेः पुरुषं जगत् शिवेन वचसा त्वा गिरिशाच्छावदामसि यथा नः सर्वमिज्जगद यक्ष्मगुं सुमना असत् अध्यवोद्यदधिभक्ता प्रथमो दैव्योऽभिषक अहिगश्च सर्वान् जम्भयन्ति सर्वाश्च यातु धान्यः असव्यस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः ये चेमागुं रुद्रा अभितो दिक्षु श्रिता सहस्रशो वैशागुं हेड ईमहे असव्योपसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नुतहार्यः उतैनौ विश्वा भूतानि सदृष्टो मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अथो ये अस्य सत्त्वानोऽहं तेभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वमुभयोरार्ग्नियोर्जां याश्च ते हस्त इषवः पराता भगवो वपा अवतत्य धनुस्त्वगं सहस्राक्षशते शुधे निशीर्य शल्यानां मुखा शिवो नः सुमना भव विद्यं तनः कपर्दिनो विशल्यो बाणवागुम् उत अनेशन्नस्येषव आपुरस्य निषङ्गतिः याते हेतिर्मीडुष्टमहस्ते बभूव ते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा नमस्ते अस्त्वायुधायानातताय धृष्णवे उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् गृणक्तु विश्वतः अथो य इषुभिस्तवारे अस्मन्निदेहितं शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यबाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय द्विषीमते पथीनां पतये नमो नमो बभ्रुषाय विव्याधिनेनानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तथा विनेक्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नमः उच्चैर्घोषाय क्रन्दयते पत्नीनां पतये नमो नमः कृत्स्नभीताय धावते सत्मनां पतये नमः नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिणे स्तेनानां पतये नमो नमो निषङ्गिण इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः श्रुकाभिभ्यो जिघागुं सद्भ्यो मुष्णतां पतये नमो नमो सिमद्भ्यो नक्तं चरद्भ्यः प्रकृन्तानां पतये नमो नमः उष्णीषिणे गिरिचराय पुलुञ्जानां पतये नमो नमः इषुमद्भ्यो धन्वाविभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमः स्यद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यः शयानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः स्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमः अश्वेभ्यो श्वपतिभ्यश्च वो नमः नमः आव्याधिनीभ्यो विविध्यन्तेभ्यश्च वो नमो नमः उगणाभ्यस्त्रगुंहतीभ्यश्च वो नमो नमः वृत्सेभ्यो वृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमः गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रति
रथपतिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः शत्रुभ्यः संग्रहीतृभ्यश्च वो नमो नमस्तक्षत्भ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः कुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषुकृभ्यो धन्वकृभ्यश्च वो नमो नमः मृगयुभ्यश्वनिभ्यश्च वो नमो नमः श्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्टाय च नमो मीढुष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृध्वने च नमो अग्र्याय च प्रथमाय च नमः आशवे च चिराय च नमः शीघ्रियाय च शीभ्याय च नमः ऊर्ध्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो जघन्याय च बुद्ध्याय च नमः सौभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमो नमः श्लोक्याय च अवसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुचेनाय च आशुरथाय च नमः शूराय च वभिन्धते च नमो भर्मिणे च वरूथिने च नमो भिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे च शुधिमते च नमस्तीक्ष्णे शवे च युधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पत्याय च नमः काट्याय च नीप्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैशम्याय च नमः कूप्याय च वट्याय च नमो वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईध्र्याय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुकाय च नमः सोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः शृंगाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च नमस्तीर्थ्याय च पूर्याय च नमः पार्याय च वार्याय च नमः प्रकरणाय चोत्तरणाय च नमः आधार्याय च आराध्याय च नमः षष्ठ्याय च प्रेण्याय च नमः सिकथ्याय च प्रवाह्याय च नमः इरिण्याय च प्रपथ्याय च नमः किगुंशिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमः स्कल्प्याय च गेह्याय च नमः काठ्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय चोल्लप्याय च नमः ऊर्व्याय च सूर्याय च नमः पर्ण्याय च पर्णशेध्याय च नमो बगुरमाणाय च भिघ्नते च नमः आखिदते च प्रखिदते च नमो वह्किरिकेभ्यो देवानागुं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नमः आनिर्हतेभ्यो नमः आमीभत्केभ्यः द्रापे अम्दसस्पते दरिद्रनीललोहिता येषां पुरुषाणाम् येषां पशूनां मा भेद्मा रोमो येषां किञ्चनाममत् या ते रुद्र शिवा तनो शिवा विश्वाः भेषजी शिवा रुद्रस्य भेषजी तया नो मृड जीवसे इमागं रुद्राय तपसे कपर्दिने चयद्वीराय प्रहरामहे मतिं यथा नश्यमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्नातुरं मृडानो रुद्रोतनो मयस्कृति क्षयद्वीराय नमसा विधेमते
यच्चञ्चयोश्च मनुरायजे पिता ददश्याम तव रुद्रप्रणीतौ मानो महान्तमुतमान अर्भकं मान उक्षन्तमुतमान उक्षितं मानो बधीस्पितरं मोतमातरं प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोके तनये मान आयुषि मानो गोषु मानो अश्वेषु रीरिषः वीरान् मानो रुद्रभामितो बधीर्हविष्मन्तो नमसा विधेमते आराते गोग्न उत पूरुषग्ने क्षयद्वीराय सुम्नमस्मेते अस्तु रक्षा च नो अधि च देव ब्रूह्यदा च नः शर्म इच्छद्विबर्हाः स्तुहि श्रुतं गर्त सदयुवानं मृगन्न भीममुपहत्नमुग्रं मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निवपन्तु सेनाः परिणो रुद्रस्य हेतिर्वृणक्तु परित्वेषस्य दुर्मतिरखायोः अवस्थिरामभवद्यस्तनुष्वमीढ्वस्तोकायतनयाय मृडया मीढुष्टम शिवतम शिवो नः सुमना भव परमे वृक्ष आयुधं निधाय कृत्तिं वसान आचर पिनाकं बिभ्रदागहि विकिरित विलोहित नमस्ते अस्तु भगवः यास्ते सहस्रकं हेतयोन्यमस्मन्निवपन्तु ताः सहस्राणि सहस्रधा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीनामुखाकृते सहस्राणि सहस्रशो ए रुद्रा अधिभूम्यां तेषाहुं सहस्रयोजने वधन्वानि तन्मसि अस्मिन् महत्यर्णवे तरिक्षे भवा अधि नीलग्रीवाश्चितिकण्ठाः शर्वा अतः क्षमाचराः नीलग्रीवाश्चितिकण्ठादिवहुं रुद्रा उपश्रिताः ए वृक्षेषु सस्मिञ्जरा नीलग्रीवा विलोहिताः ए भूतानामधिपतयो विशिखा सत्त्वपर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनानन् ये पथां पतिरक्षय ऐलवृदाय व्युधः ये तीर्थानि प्रचरन्ति श्रुतावन्तो निषङ्गिणः एतावन्तश्च भूयापुंसश्च दिशो रुद्राहितस्थिरे तेषाहुं सहस्रयोजने बधन्वानि तन्मसि नमो रुद्रेभ्यो ए पृथिव्याये एन्तरिक्षे ए दिव्ये शामन्नो वातो वर्षमिषवस्तेभ्यो दश प्राचीर् दश दक्षिणा दश प्रतीचेर् दशोधीचेर्दशोद्वास्तेभ्यो नमस्ते नो मृडयन्तु ते यद्विष्मो यश्च नो द्वेष्टितो भोजं मे दधामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नव्यो अप्सुय ओषधीषु यो रुद्रो विश्वाभुवना विवेश तस्मै रुद्राय नमो अस्तु नमोऽस्तु हि यस्विषुस्तु धन्वायो विश्वस्य क्षयति भेषजस्य एक्ष्वामहेसौ मनसाय रुद्रं नमोभिर्देवमसुरन्धुवस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषजो यगं शिवाभिमर्शनः एते सहस्रमयुतं पाशा मृत्योमर्त्यायहं तवे आनः यज्ञस्य मायया सर्वानव यजामहे मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि प्राणानां ग्रन्थिरसि रुद्रो मा विशान्तकः तेनान्येन आप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदाशिवम् ॐ शान्तिः शान्तिः शान्तिः। ओं नमो भगवते रुद्राय ओं नमस्ते रुद्रमन्यव उदोत इषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुत ते नमः यात इषु शिवतमा शिवं बभूवते धनुः शिवा शरव्या यातवतयानो रुद्रमृडया याते रुद्र शिवा तनूरघोरा पापकाशिनी तयानस्तनुवाशन्तमया गिरिशन्ताभिचाकशीः यामिषं गिरिशन्तहस्ते बिभर्ष्यस्तवे शिवाङ्गिरित्रतां कुरु माहितुंसीः पुरुषं जगत् शिवेन वचसा त्वा गिरिशाच्छा वदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत् अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषक् अहीगिश्च सर्वा आञ्जं भयन् सर्वा आश्च यातु धान्यः
असौ यस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः ये चेमागुं रुद्रा अभितो दिक्षु श्रिताः सहस्रशो वैशागुं हेड ईमहे असौ योपसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नुदहार्यः उतैनं विश्वभूतानि सदृष्टो मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अथो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वमुभयोरार्त्नियोर्ज्याम् याश्च ते हस्त इषवः पराता भगवो वप अवतत्य धनुस्त्वगं सहस्राक्षशते शुभे निशीर्य शल्यानां मुखा शिवो नः सुमना भव विद्यन् धनुः कपर्दिनो विशल्यो बाणवागुम् उत अनेशन्नस्येषव आभुरस्य निषङ्गतिः याते हेतिर्मीढुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज नमस्ते अस्त्वायुधायानातताय धृष्णवे उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अथोय इषुदिस्तभारे अस्मन्निधेहितं शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकालाग्नि कालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय त्विषीमते पथीनां पतये नमो नमो बभ्रुषाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तथा विनेक्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नमः उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृत्स्नवीताय धावते सत्त्वनां पतये नमः नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिणे स्तेनानां पतये नमो नमो निषङ्गिण इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्तायोनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः सृकाविभ्यो जिघाकुंसभ्यो मुष्णतां पतये नमो नमोऽसिमद्भ्यो नक्तञ्चरद्भ्यः प्रकृन्तानां पतये नमो नमः उष्णीषिणे गिरिचराय कुलञ्चानां पतये नमो नमः इषुमद्भ्यो धन्वाविभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यः शयानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभापतिभ्यश्च वो नमो नमो अश्वेभ्योऽश्वपतिभ्यश्च वो नमः नम आव्याधिनीभ्यो विविध्यन्तेभ्यश्च वो नमो नमः उगणाभ्यस्त्रगं हतीभ्यश्च वो नमो नमो
गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रतिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः शत्रुभ्यः संग्रहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्चिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषुकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमो मृगयुभ्यश्वनिभ्यश्च वो नमो नमः श्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्टाय च नमो नीडुष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृध्वने च नमो अग्र्याय च प्रथमाय च नम आशवे चाजिराय च नमः शीघ्रियाय च शीभ्याय च नम ऊर्म्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो जघन्याय च बुद्धियाय च नमः सौभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः स्तोक्याय च सान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेनाय च आशुरथाय च नमः शूराय च वभिन्दते च नमो वर्मिणे च वरूथिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुत सेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे चेषु धिमते च नमस्ते क्षेषवे च युधिने च नमः स्वा युधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईद्रियाय च तप्याय च नमो वात्याय च रेष्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कूल्याय च नमः वार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च नाद्याय च नमः षष्ट्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च नमः इरण्याय च प्रपथ्याय च नमः किगुंशिलाय च क्षयनाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमस्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेष्ट्याय च नमः पागुंसभ्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सोर्म्याय च नमः पर्ण्याय च पर्णशद्याय च नमोपगुरमाणाय च भिघ्नते च नमः आक्षिदते च प्रक्षिदते च नमो वह्किरिकेभ्यो देवानागुं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नमः आनिर्हतेभ्यो नमः आमीवत्केभ्यः
द्रापे अन्धसस्पते दरिद्रन्नीललोहित येषां पुरुषाणामेषां पशूनां माभेर्मारोमो येषां किञ्चनाममत् या ते रुद्रशिवा तनूः शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी तया नो मृडजीवसे इमागुं रुद्राय तवसे कपर्धिने क्षयद्वीराय प्रभरामहे मतिं यथा न शमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरं मृडानो रुद्रो तनोमयस्कृधिक्षयद्वीराय नमसा विधेमते यच्चञ्छयोश्च मनुराय चेपिता तदश्याम तव रुद्र प्रणीतौ मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितं मानो वधीः पितरं मोत मातरं प्रियामानस्तनुवो रुद्ररीरुषः मानस्तोकेतनये मान आयुषि मानो गोषु मानो अश्वेषु रीरिषः वीरान् मानो रुद्रभामितो वधीरः विष्मन्तो नमसा विधेमते आरात्ते गोघ्न उत पूरुषग्ने क्षयद्वीराय सुम्नमस्मेते अस्तु रक्षा च नो अधि च देव ब्रूह्यधा च नः शर्म यच्छद्विबर्ह आह स्तुहि श्रुतं कर्त सदं युवानं मृगन्न भीममुपहत्नुमुग्रं मृडा चरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निव पन्तु सेना आह परिणो रुद्रस्य हेतिर्वृणक्तु परित्वेषस्य दुर्मतिरघायोः अवस्थिरामघवद्भ्यस्तनुष्वमीढ्वस्तोकाय तनयाय मृडय मीढुष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधं निधाय कृत्यं वसान आचर पिनाकं बिभ्रतागहि विकिरिद विलोहित नमस्ते अस्तु भगवः यास्ते सहस्रकुं हेतयोऽन्यमस्मन्निव पन्तु ताः सहस्राणि सहस्रधा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृधि सहस्राणि सहस्रशो ये रुद्रा अधिधूम्याम् तेषाकुं सहस्रयोजने वधन्वानि तन्मसि अस्मिन् महत्यर्णवे एन्तरिक्षे भवा अधि नीलग्रीवाश्चितिकण्ठा आशर्वा अधः क्षमाचराः नीलग्रीवाश्चितिकण्ठादिवकुं रुद्रा उपश्रिताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासः कपर्दिनः ये अन्नेषु विविद्यन्ति पात्रेषु पिबतो जनान् ये पथां पथि रक्षय ऐलभृदायव्युदः ये तीर्थानि प्रचरन्ति सृकावन्तो निषङ्गिणः य एतावन्तश्च भूयाकुंसश्च दिशो रुद्रावितस्थिरे तेषाकुं सहस्रयोजने वधन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यां ये एन्तरिक्षे ये दिव्येषामन्नं वातो वरुषमिषवस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वास्तेभ्यो नमस्ते नो मृडयन्तु ते यन्विष्मो यश्च नो द्वेष्टितं वो जम्भे दधामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नौ यो अप्सुय ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तमुष्टु हि यस्विषुः सुधन्वायो विश्वस्य क्षयति भेषजस्य यक्ष्वा आमहेसौ मनसाय रुद्रन्नमो ओभिर्देवमसुरन्दुवस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभे एष जोयगुं शिवाभिमर्षणः ये ते सहस्रमयुतं पाशा मृत्यो मर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वानपयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि
प्राणानां ग्रन्थिरसिरुद्रो महाविशान्तकः तेनान्नेन आप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदाशिवोम। ओम शांति शांति शांति। Thank you. Now Chamakam will commence. Request all Rudrabhisekham performers to get the Shivalingam ready for the puja after Chamakam. Thank you. अग्ना विष्णु सजोषसे मा वर्धन्तु वाङ्गिरः युम्नैर्वाजेभिरागतम् वाजश्च मे प्रसवश्च मे प्रहितिश्च मे प्रसितिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तञ्च म आधीतञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च म ओजश्च मे सहश्च म आयुश्च मे जरा च म आत्मा च मे तनुश्च मे शर्म च मे वर्म च मे अङ्गानि च मे स्थानि च मे परुगुंषि च मे शरीराणि च मे ज्येष्ठं च म आधिपत्यं च मे मन्युश्च मे वामश्च मे वश्च मे म्भश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वश्मा च मे त्रागुया च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वशश्च मे निश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमाणं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भूतं च मे भविष्यश्च मे सुगं च मे सुपतं च मरुद्धं च मरुद्धिश्च मे क्लुप्तं च मे क्लुप्तिश्च मे मतिश्च मे सुमतिश्च मे शञ्च मे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविश्च मे ज्ञात्रं च मे सूश्च मे प्रसूश्च मे सीरं च मे लयश्च मरुतं च मे मृतं च मे यक्ष्मं च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्वं च मे नमित्रं च मे भयं च सुगं च मे शयनं च मे शूषा च मे सुदिनं च मे च मे सूनृता च मे पयश्च मे रसश्च मे धृतं च मे मधु च मे शक्तिश्च मे सपीतिश्च मे कृषिश्च मे वृष्टिश्च मे चैत्रं च म औद्भिद्यं च मे रयिश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे विभु च मे प्रभु च मे बहु च मे भूयश्च मे पूर्णं च मे पूर्णतरं च मे क्षितिश्च मे कूयवाश्च मे नञ्च मे शुश्च मे विहयश्च मे यवाश्च मे माशाश्च मे तिलाश्च मे मुक्ताश्च मे हल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्कवश्च वेणवश्च मे नाव श्यामाकाश्च मे नीवाराश्च मे अश्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे सीसं च मे त्रपुश्च मे श्यामं च मे लोहं च मे निश्च म आपश्च मे विरुधश्च म ओषधयश्च मे कृष्टपत्यं च मे कृष्टपत्यं च मे ग्राम्याश्च मे पशव आरण्याश्च यज्ञेन कल्पन्तां वित्तं च मे वित्तिश्च मे
भूतञ्च मे भूतिश्च मे वसुच मे वसतिश्च मे कर्म च मे शक्तिश्च मे तश्च म एमश्च म इतिश्च मे गतिश्च मे अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूषा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे धाता च म इन्द्रश्च मे विष्णुश्च म इन्द्रश्च मे स्मिनौ च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वेश मे देवा इन्द्रश्च मे पृथिवी च म इन्द्रश्च मे अंतरिक्षं च म इन्द्रश्च मे द्यौश्च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे मूर्धा च म इन्द्रश्च मे प्रजापतिश्च म इन्द्रश्च मे अगुंसुश्च मे रश्मिश्च मे दाभ्यश्च मे दिपतिश्च म उपागुंसुश्च मे दर्यावक्ष म ऐन्द्रवायवश्च मे मैत्रावरुणश्च मास्मिनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्ती च म आक्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मरुतुग्रहाश्च मे तिग्राह्याश्च माइन्द्रयश्च मे वैश्वदेवश्च मे मरुत्वदीयाश्च मे माहेन्द्रश्च म आदित्यश्च मे सार्त्रश्च मे सारस्वतश्च मे पौष्णश्च मे पार्थिवतश्च मे आर्योजनश्च मे इद्भश्च मे बर्हिश्च मे वेदिश्च मे दृष्णियाश्च मे सुषश्च मे समसाश्च मे ग्रावाणश्च मे स्वरवश्च मौपरवाश्च मे दिशवनी च मे द्रोणकलशश्च मे वायव्यानि च मे पूतभुश्च म आधवनीयश्च म आग्नीयश्च मे हविर्धानं च मे गृहाश्च मे चदश्च मे पुरोडाशाश्च मे पचदाश्च मे वभृतश्च मे स्वगाकारश्च मे अग्निश्च मे घर्मश्च मेऽर्कश्च मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे दितिश्च मे द्यौश्च मे शक्वरीरङ्गुलयो दिशश्च मे यज्ञेन कल्पन्तामृक्ष मे साम च मे स्तोमश्च मे यजुश्च मे दीक्षा च मे तपश्च मरुदुश्च मे वृतञ्च मे होरात्रयो वृष्ट्या बृहद्रथन्तरे च मे यज्ञेन कल्पेताम् गर्भाश्च मे वत्साश्च मे त्रयविश्च मे त्रयवी च मे दित्यवाच्च मे दित्यौही च मे पश्चवाश्च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाच्च मे तुर्यौही च मे पष्टवाच्च मे पष्टौही च म उक्षा च मे वशा च म ऋषभश्च मे देहश्च मे नट्वाञ्च मे धेनुश्च म आयु यज्ञेन कल्पतां प्राणो यज्ञेन कल्पतामपानो यज्ञेन कल्पत व्यानो यज्ञेन कल्पता चक्षुर्यज्ञेन कल्पता श्रोत्रं यज्ञेन कल्पता मनो यज्ञेन कल्पतां वाक् यज्ञेन कल्पतामात्मा यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पताम् एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च म एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च म एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च म एकत्रिंशश्च मे त्रयस्त्रिंशश्च मे चतुष्षश्च मे ष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे ष्टाविंशतिश्च मे द्वात्रिंशश्च मे षट्त्रिंशश्च मे चत्वारिंशश्च मे चतुश्चत्वारिंशश्च मे
चत्वारि गुंसश्च मेवाजश्च प्रसवश्चाभिजश्च क्रतुश्च सुवश्च मूर्धा च व्यश्नियाश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च इडा देवहुर्मनुर्यज्ञनीर्बृहस्पतिरुत्तामदानि शगुं विशद्विश्वे देवा सूक्तवाच पृथिवीमा कर्मा माहि गुंसीर्मधुमनिष्ये मधुजनिष्ये मधु वक्ष्यामि मधु वदिष्यामि मधुमती देवेभ्यो वाचमुक्ता शगुं शुश्रूषेण्यां मनुष्ये भ्रस्तं मा देवा अवन्तु शोभायै पितरोऽनुमदन्तु ॐ शान्ति शान्ति शान्तिः ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः श्री गुरुभ्यो नमः हरिः ओम् Get ready for the Panchopacharam. First take a flower or petal, dip it in Chandanam and offer it to Lord Shiva. Om Hrim Hom Namah Shivaya Gandhadvaran Duradharshan Nityabhushtangarishini Ishwarigum Sarvabhutanam Tamihopafvaye Shriyam Lam Prathivyatmane Gandham Kalpayami Samarpayami. Now get ready to offer Archana with flowers or Akshata. Ham Akashatmane Pushpam Kalpayami. Om Hrim Hom Namah Shivaya. Om Bhavaya Devaya Namaha. Om Sharvaya Devaya Namaha. Om Ishanaya Devaya Namaha. Om Pashupataye Devaya Namaha. Om Rudraya Devaya Namaha. Om Ugraya Devaya Namaha. Om Bhimaya Devaya Namaha. Om Mahato Devaya Namaha. Om Bhavasya Devasya Patnyai Namaha. Om Sharvasya Devasya Patnyai Namaha. Om Ishanasya Devasya Patnyai Namaha. Om Pashupate Devasya Patnyai Namaha. Om Rudrasya Devasya Patnyai Namaha. Om Ugrasya Devasya Patnyai Namaha. Om Bhimasya Devasya Patnyai Namaha. Om Mahato Devasya Patnyai Namaha. Om Purve Sharvaya Kirtimurtaye Namaha. Om Ishanyam Bhavaya Jalamurtaye Namaha. Om Uttare Rudraya Agnimurtaye Namaha. Om Vayavyam Ugraya Vayumurtaye Namaha. Om Paschime Bhimaya Akashamurtaye Namaha. Om Nairutyam Pashupataye Yajamana Murtaye Namaha. Om Dakshine Mahadevaya Soma Murtaye Namaha. Om Agneyam Ishanaya Surya Murtaye Namaha. Om Nidhanapataye Namaha. Om Nidhanapatantikaya Namaha. Om Urdhvaya Namaha. Om Urdhvalingaya Namaha. Om Hiranyaya Namaha. Om Hiranyalingaya Namaha. Om Suvarnaya Namaha. Om Suvarnalingaya Namaha. Om Divyaya Namaha. Om Divyalingaya Namaha. Om Bhavaya Namaha. Om Bhavalingaya Namaha. Om Sharvaya Namaha. Om Sharvalingaya Namaha. Om Shivaya Namaha.
Om Shivalingaya Namaha. Om Jvalaya Namaha. Om Jvalalingaya Namaha. Om Atmaya Namaha. Om Atmalingaya Namaha. Om Paramaya Namaha. Om Paramalingaya Namaha. Etat somasya suryasya sarvalingaggasthapayati pani mantram pavitram. Sadyo jatam prabadhyami sadyo jataya vai namo namaha. Bhave bhave nati bhave bhavasvamam. Bhavodbhavaya namaha. वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्यो तघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। ओम ह्रीं ह्रौं नमः शिवाय। पुष्पं समर्पयामि। अथ धूपम। Please light agarbatti and offer to Lord Shiva. Om ह्रीं ह्रौं नमः शिवाय। कैलास शिखरे रम्ये शंकरस्य शिवालये देवतास्तत्र मोदन्ते तन्मे मनः शिव संकल्पमस्तु। ओम ह्रीं ह्रौं नमः शिवाय। धूपमाघ्रापयामि। धूपानन्तरमाचमनीयं समर्पयामि। अथ दीपम। ऑफर द एकदीपम। ओम ह्रीं ह्रौं नमः शिवाय। ओम उद्दीव्यस्वजातवेदो पघ्नन् निर्वृतिं मम पशोगिश्च मह्यमावह जीवनं च दिशो दिशा। एकदीपं सन्दर्शयामि। आचमनीयं समर्पयामि। अथ नैवेद्यम्। Take some water in your hand, sprinkle on the ground, draw a square with your ring finger on the ground. Write Shri within it in the language that you know. Place the Naivedyam on top. Put some flowers, offer some flowers on the Naivedyam. Take some water and offer around the Naivedyam and on the Naivedyam, chanting the Gayatri Mantra. Om Bhurbhuvassuvaha Tatsavidurvarenyam Bhargo Devasya Dhimahi Dhiyo Yo Na Prachodayat Devasavita Prasuva. This is for morning time. Satyam Vartena Varishinchami. For those who are in evening, Devasavita Prasuva Ratantva Satyena Varishinchami. Amritamastu Amrutopastarnamasi. Offer the Panchavayu Mudras. Om Pranaya Swaha. Apanaya Swaha. Jnanaya Swaha. Udanaya Swaha. Samanaya Swaha. Brahmane Swaha. Om Hrim Hom Namah Shivaya. Nivedyan Nivedayami. Offer a little bit of water. Madhye Madhye Amritapaniyam Samarpayami. Achamaniyam Samarpayami. Get ready for Karpura Arati. Ring the bell. Offer the Karpuram. Om Namaste Astu Bhagavan Vishveshwaraya Mahadevaya Triyambakaya Tripurantakaya Trikalagni Khalaya Kalagni Rudraya Neelakanthaya Mrityunjayaya Sarveshwaraya Sadashivaya Sriman Mahadevaya Namaha.
Hrim Om Namah Shivaya. Karpur Niranjanam Sandarshayami. Offer to Lord Shiva and then offer to your guests and then finally yourself. Raksha Rakshan Dharayami. Namaskaromi. Sakalaradhanai Swarchitam. Take some flowers in your hand to offer mantra pushpam. Om Yopam Pushpam Veda Pushpavan Prajavan Pashaman Bhavati Chandramava Apam Pushpam Pushpavan Prajavan Pashaman Bhavati Ya Evam Veda Yopam Ayatano Veda Ayatanavan Bhavati Hrim Om Namah Shivaya Vidokta Mantra Pushpanjalin Samarpayami Adha Rajopacharam. If you have the items, you can show the Rajopacharam items. Otherwise, just offer Akshata. Om Grihana Parameshana Saratne Chhatra Chamare Darpanam Yajananjaiva Rajabhogaya Yatnataha. Om Hrim Om Namah Shivaya Darpanam Samarpayami. Om Hrim Om Namah Shivaya Tal Vrantam Samarpayami. Om Hrim Om Namah Shivaya Vyajanakan Samarpayami. Om Hrim Om Namah Shivaya Chhatran Dharayami. Om Hrim Om Namah Shivaya Chamaram Samarpayami. Om Hrim Om Namah Shivaya Dhvajan Samarpayami. Om Hrim Om Namah Shivaya Samasta Rajopacharan Samarpayami. Chaturvedam. Om Swasti Devadevottame Devata Sarvabhaume Akhilanda Koti Brahmanda Nayaka Chaturveda Priye Chaturvedam Avadharaya. Om Agnimele Purohitam Yajnasya Deva Mritvijam Hotaram Ratnadhatamam. Harihi Om Harihi Om. Swasti Aham Rudrabhisekham Bhischarami Aditye Ruta Vishwadevaihi. Aham Mitra Varuno Bhabhi Bharyaham Indragni. Aham Ashvino Bha. Aham Soma Mahanasam Divaryahan Tvashta Aramuta Poshanam Bhagam. Aham Dadhami Dravinam Havishmade Supravye Yajamanaya Sunvate. Om Swasti Ished Vajavasta Deva Vasavita Pratpayato Srethatamaya Karmane. Om Tagambakam Yajamahe Gajamahe Tagambakam Yajamahe Suganthikam Suganthi Yajamahe Tagambakam Yajamahe Suganthim Tagambakamitre Ambakam Yajamahe Suganthikam Suganthi Yajamahe Suganthim Puttivarthanam Pushtivardhanagam Suganthaya Jamahe Suganthim Pushtivardhanam Suganthim Pushtivardhanam Pushtivardhanagam Suganthim Pushtivardhanam Suganthimiti Suganthim Pushtivardhanamiti Pushtivardhanam Urvarakamiva Varvarakamurvarakamiva Pandanat Rokamiva Bandhanat Eva Bandhanat Eva Bandhanan Mrityor Bandhanat Eva Bandhanan Mrityo Bandhanan Mrityor Bandhanat Mrityor Paksheya Mrityor Bandhanat Mrityor Paksheya Mrityor Maksheya Mrityor Maksheya Bama Maksheya Mrityor Maksheya Bama Maksheya Mamritata Ravatan Ma Maksheya Mamritat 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 Amritat Jabatat
केशते तकेश केशते रुद्र रुद्रत केश केशते रुद्र ते रुद्ररुद्रते ते रुद्र भागो भागो रुद्रते ते रुद्र भागः रुद्र भागो भागो रुद्र रुद्र भागस्तन्तं भागो रुद्र रुद्र भागस्तं भागस्तन्तं भागो भागस्तञ्जुषस्वजुषस्वतं भागो भागस्तञ्जुषस्व तञ्जुषस्वजुषस्वतं तञ्जुषस्वतेन तेन जुषस्वतं तञ्जुषस्वतेन जुषस्वतेन तेन जुषस्वजुषस्वतेन वसेन वसेन तेन जुषस्वजुषस्वतेन वसेन तेन वसेन वसेन तेन तेन वसेन परः परो वसेन तेन तेन वसेन परः अवसेन परः परो वसेन वसेन परो मोजवतो मोजवतः परो वसेन वसेन परो मोजवतः परो मोजवतो मोजवतः परः परो मोजवतो तिति मोजवतः परः परो मोजवतोति मोजवतो तिति मोजवतो मोजवतोतिः यति मोजवतो मोजवतोतिः मोजवत इति मोजवतः अतिते यत्यते यवतत धन्वा वतत धन्वे यत्यते यवतत धन्वा यह्यवतत धन्वा वतत धन्वे यवतत धन्वा पिनाकः तप्पिनाक हत्तो वतत धन्वे यवतत धन्वा पिनाकः स्तः अवतत धन्वा पिनाकः तप्पिनाकः हत्तो वतत धन्वा पिनाकः स्तकृत्तिवा कृत्तिवा सा पिनाकः हत्तो वतत धन्वा पिनाकः स्तकृत्तिवोऽसोः अवतत धन्वेत्यवतत धन्वा पिनाकः स्तकृत्तिवासा कृत्तिवासा पिनाकः स्तपिनाकः स्तकृत्तिवोऽसोः कृत्तिवासः पिनाकः स्तगिति पिनाक हस्तः कृत्तिवासा इति कृत्तिवासाः त्र्यम्बकं यजामहगित्याह मृत्योर्मोक्षे यमामृतातिथि वा वै तताः उत्किरन्ति भगस्य लीप्सन्ते मोते गत्वा सजन्ते यथा जनयते वसङ्करोति तादृगे बतत् एषते रुद्रभागयत्याह निरवत्यै अप्रतीक्षमायन्ति अपः परिषिञ्चति रुद्रस्यान्तर्हत्यै प्रभा एते अस्मान् लोकाच्चवन्ते त्र्यम्बकैश्चरन्ति आदित्यं चरुं पुनरेत्य निर्वपति इयं वा अदितिः अस्यामेव प्रतितिष्ठन्ति। ओम स्वस्ति अग्न आयाहि वीतये गृणानो हव्यदातये निहोता सत्सि बर्हिषि हरिः ओम एतत्सामगायन्नास्ते हा भूहा भूहा भू अहमन्नमहमन्नमहमन्नम् अहमन्नादो होमन्नादो होमन्नादः अहग्श्लोककृदहग्श्लोककृदहग्श्लोककृत अहमस्मि प्रथमजा ऋतास्य पूर्वं देवेभ्यो अमृतस्य न भायि यो मा ददाति स इदेव मा वाह अहमन्नमन्नमदन्तमामि अहं विश्वं भुवनमभ्यभवां सुवर्णज्योतिः य एवं वेद इत्युपनिषत्। ओम स्वस्ति शन्नो देवीरभिष्टय आपो भवन्तु पीतये शय्योरभिस्रवन्तु नः। हरिः ओम ओम लं नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारं
अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। ओम स्वस्ति अधातो दर्शपूर्णमासो व्याख्यास्यामः प्रातः सायम् अग्निहोत्रं हुत्वा अन्यमाहवनीयं प्रणीय अग्निनन्वा दधाति न गतस्योऽन्यमग्निं प्रणयति आद्यं पुरुषमीशानं पुरुहूतं पुरस्कृतं ऋतमेकाक्षरं ब्रह्मा व्यक्ताव्यक्तं सनातनं हरिः ओम। ओम ह्रीं ह्रौं नमः शिवाय। समस्त वेद पारायणं समर्पयामि। Before we conclude with Ashirvada mantras, a quick puja for Nandi Bhagwan. If you have the Abhishekam Jalam and flowers offered to Lord Shiva, do puja only with that. Om. Keep Nandi on a small plate in front of Lord Shiva. Om Sri Nandikeshwaraya Namaha. Offer a little bit of Abhisheka Jalam on top of Sri Nandi. Om Yasso Shringassu Vrishabhaha Kalyano Drona Ahitaha Karshivala Praganena Vrishabhena Yajamahe Vrishabhena Yajamanaha Akrurene Vasarpisha Mridhascha Sarva Indrena Pritanascha Jayamasi Yasyaya Mrishabho Harihi. Om Nandikeshwaraya Namaha. Shivabhisheka Jalam Samarpayami. Gandham Samarpayami. Offer flowers offered to Lord Shiva to Nandi. Shiva Nirmalyam Samarpayami. Offer Dhupam and Deepam. Om Sri Nandikeshwaraya Namaha. Dhupam Samarpayam. Dhupam Agrapayami. Deepam Sandarshayami. Take some Naivedyam, offer to Lord Shiva and offer it to Lord Nandi. Om Bana Ravana Chandesha Nandi Bhringirita Dayaha Mahadeva Pasadoyam Sarve Grindhantu Shambhavaha. Om Sri Nandikeshwaraya Namaha. Do a Karpura Arti to Nandi Bhagwan. And then keep Nandi Bhagwan back in front of Lord Shiva. Om Rajadhirajaya Prasahya Sahine Namo Mayam Vai Shravanaya Kurmahe Same Kamang Kamakama Yamahyam Kameshwaro Vai Shravano Dadhatu Kuberaya Vai Shravanaya Maharajaya Namaha. Om Sri Nandikeshwaraya Namaha. Karpur Niranjanam Dandarshayami Raksha Dharayami Namaskaromi Sakala Radhanai Swarchitam. Om Hrim Haum Namah Shivaya. Atha Ashirvada Mantram. Om Ashtachakra Navadvara Devanam Pura Yodhya Tasyagum Hiranmaya Koshaha Swarge Loka Jyoti Shavritaha Yovaita Am Brahmano Veda Amritena Vritam Puri Tasmai Brahmacha Ayukketim Prajan Daduh Ridhyasma Havyair Namaso Pasadya Mitran Devam Mitradheyanno Astu Anuradhan Havisha Vardhayantaha Shatanjivema Sharadas Saviraha Sumangali Riyam Vadhurimagun Sameta Pashyata Saubhagyamasye Datvayata Stam Viparetana Imamatnamindramidvasuputragum Subaga Ankruno Dasha Asyam Putrana Dehi Patimeka Dasham Kridhi.
पर्याप्त्या अनन्तरायाय सर्वस्तोमोतिरात्र उत्तममहर्भवति सर्वस्याप्त्ये सर्वस्य जित्ये सर्वमेव तेनाप्नोति सर्वं जयति रोचनो रोचमान शोभन शोभमान कल्याणः ओम श्री सांब परमेश्वराय नमः प्रार्थना टू लॉर्ड शिवा ओम शिवं शिवकरं शांतं शिवात्मानं शिवोत्तमं शिवमार्गं प्रणितारं प्रणतोऽस्मि सदा शिवों महादेवं महेशांगं महेश्वर उमापतिं महादेवं गुरुं वंदे महाभयविनाशनम् ओम श्री सांब परमेश्वराय नमः ओम नमः शिवाय नमः प्रार्थनां समर्पयामि. All of you, those who are performing puja, either offer a namaskaram from your place or do a pradakshina namaskaram. Om yani kani cha papani janmantarakrtani cha tani vinashyanti pradakshina pade pade अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्य भावेन रक्ष रक्ष महेश्वर. ओम ह्रीं ह्रौं नमः शिवाय प्रदक्षिण नमस्कारं समर्पयामि. क्षमा प्रार्थना. ओम मंत्रहीनं क्रियाहीनं भक्तिहीनं परमेश्वर यत्पूजितं मया देव परिपूर्णं तदस्तु मे. यदक्षरं पदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देवा प्रसीद परमेश्वर. आवाहनं न जानामि विसर्जनं पूजा विधिं न जानामि क्षमस्व परमेश्वर. अपराध सहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मां मत्वा क्षमस्व परमेश्वर. ओम ह्रीं ह्रौं नमः शिवाय क्षमा प्रार्थनां समर्पयामि. I request Ravichandran, if you want to chant some. No, I think we are done. Shanti mantras also are done, so I think we are good. Om ह्रीं ह्रौं नमः शिवाय. अनया पूजा अनया रुद्राभिषेक श्री रुद्रदेवता श्री रुद्रदेवता प्रियता श्री रुद्रदेवता प्रसाद सिद्धिरस्तु तथास्तु. The Rudrabhisekham and puja is completed now. If all of you are doing daily Shiva puja, Yathasthanam is not required. But if you are doing Shiva puja only now and then, you can do the Yathasthanam now. Yathasthanam means releasing Shiva invoked in the Shiva Lingam. Now, people may say Shiva is always there in the Shiva Lingam. That is also correct. But again, it's a safe practice to follow. If you are not doing daily puja, to invite Shiva when you're doing puja and to release the energy after the puja is over. So take some flowers, those who want to do Yathasthanam, and offer it to Lord Shiva. Asmin linge avahita Sri Pancharudram Yathasthanam padittha payami kshemaya punaragamana cha idudvasya. Touch the Shiva Lingam and move it to the left slightly. That is enough. So the puja has been completed now. Thanks for doing the puja. Thanks for the chants. Today's chanting was remarkable. First, all congratulations to Ravi for doing a fantastic mentoring job for those people who are learning Rudram. One by one, today's Nagarishita's chant was spectacular.
she was nervous. I think her voice was shaking a little bit. That's why I detected. Is it true, Nagarishita? Were you nervous? Yes, Guruji, my little one has woken up, so I suddenly was like, I was tensed. No, but did you ever become nervous? Did your voice you felt was shaking here and there? No, Guruji, I didn't think. Okay, no. Sometimes some voices have a natural tremble. So I was not sure whether it was a natural tremble or it was a slight tremor just because of nervousness. It happens. But now that you confirm that it is a natural one, that's fine. Overall, I can tell you one thing. You know every single inch or centimeter or whatever of Rudra. Very easily, anywhere you go to chant, you'll be among the top. For example, if there are 121 people, I can easily say you'll be among the top 10. Easily, possibly among the top 3. Depending on the quality, possibly number 1. Now, that is only based on a single Rudra. Now, to maintain that quality over 11 Rudrams, etc., that is a different issue. I'm just talking about a single Rudram, competency, knowledge, detailing. It was near perfect. Gayatri was passing nearby, she was just walking by me. She didn't even know who was chanting. She just stopped for a few seconds and said that is one of the best chants that she has heard from the team members. It was truly amazing, very, very satisfying. I actually have nothing to comment. It was complete. I have no comments. I don't know what to say. It was good. It was that good. That too, coming live and chanting continuously is not easy. And for the first time and coming and doing it in this way with such detailing. I mean, you have imbibed every single thing I have shared in the class. It is amazing. Well done, Nagarishita. Spectacular. Thank you. All because of your blessings and your YouTube videos. And when I started learning YouTube from videos, I was stuck at some point where if I'm doing right or wrong, then that time I found from Praveen G. Adigopala. He mentored me initially. So from that point, I have picked up. And this year's Rudram classes were awesome. Like the technique, syllable chanting technique was, I don't have words. I went back again and I started learning again. Those were my methods of learning. And Ravi Ji's mentoring he is so patient and he taught everything very patiently. Thank you so much, Ravi Ji, and thank you so much, Guruji and Guruma. Let me get back to the gallery view. You see, all can run in Olympics, right? Once you enter into the Olympics, it means, I have said this example many times, that means you're world class. You cannot be in an Olympic race unless you're world class. But the gap between, say, 9 point, I don't know what's the world record right now. Suppose it is, I don't know, 9.5 seconds. The difference between 9.5, 9.49, 9.48 is huge. Between gold medal and silver medal and bronze medal. And so it is that extra edge which I saw today that you have, that is like a gold medal winning performance. I just hope you keep it up and keep up the good work. I expect to see the same in Chamakam and in Devi Matmyam. So no excuses for you. Okay? No, sir. No, Guruji. I'll continue my learning. Yeah, good. You have it. Don't let it go to your head though. That's the most important thing. But I know you want. So well done, Nagarishita. Thank you. Second recitation by Sunita Manyam. Very, very good. I have high regards for Sunita Manyam because
to unlearn and learn and come to this level of correct chanting is a Bhagirata Prayatna. Many have tried and they are still struggling, but she did a very good job. So as usual, Sunita Manyam, just for your attitude, just for your positive attitude, just for taking on the challenge, I think you deserve a special medal for that. Many people give up and say, I can do only so much. But I have discovered a new Sunita Manyam that I'm a little in awe of, because she has discovered something in herself, what I call the caterpillar to butterfly movement. She has learned to fly. So how far you fly, how long you fly, how high you fly, it's only in your thing. Again, don't let it go to your head. People will praise you. People will possibly fall at your feet, seek your blessings, and that's the time we start losing balance. It's a common advice to everybody. So just keep that in mind. But well done, Sunita. Lakshmi Kavya, very well done. Lakshmi Kavya was one of those chanters I think I just heard in the Rudram class, and I straight away promoted her to Rudram 99 because she has a stuff in her. I would just suggest a little more detailing, which will come. The thing is, all of you are chanting from a distance, learning from a distance, and you don't have this, unfortunately, you don't have this opportunity to chant in a group. So people like you, Lakshmi Kavya, when you chant in a group, very quickly, the small things you will just fix and know what to fix without even pointing out. So here I'm just possibly nitpicking, but you were there. I think it was Alamelu who commented, oh, she's chanting so fast. People have no idea what happens in these big events, what speed people go. I'm talking about proper chanting, not about improper chanting, but proper chanting also goes at top speed. And you were there. You did very well. Okay, Lakshmi Kavya. And I'm looking forward to you learning Devi Matmyam, Chamakam, Mahanyasam, everything. No excuses. Yes, Guruji. Next recitation for Meenagiri. So this is another lady like who just absorbs and absorbs and absorbs like a sponge and is like so humble and quiet. There are some people with whom I have to be very careful whatever I say because they just take it as what we call in Tamil Vedavakyam. She's one of those. So I should be very careful not even to joke because she may think it is serious and she'll take it seriously. Very competent chant, very good chant, technically sound. Nothing to really comment. The only thing I could comment was probably you were taking a little pause after Dishan Chapata Ye Namo Namo Vrikshe. I don't know, in between, like, but that's again nitpicking, swara wise there was no issue, everything was good. Okay. So don't take no, forget that comment. It was all good. Otherwise you'll start tearing your hair about it. Okay. You did very well. Okay. Very good. And then Chamakam recitation by Hemaji. Hemaji, for the first recitation, it was very good. But there are spots that need a little fixing on swaras. You have learned very well, but I do feel that you're still not intimately familiar with Chamakam, for which you have to listen to it a lot of times because learning is done in several ways. One is technical learning, one is just picking up by listening, and one is practicing listening after practicing. After practicing, when one listens, it makes a lot of difference. I'm sure Ravi will help in making small fixes that you have had. But for the first chant, that too coming online on YouTube, very well done. All the best. Thank you. Finally, for Ravi, great recitation on the Ganapatham. Very well done. And special thanks to Ravi also for mentoring all the students and doing a tremendous job. Vedic chanting is something I've always been cautious of
not interesting so far to anyone, though I have done for shlokas and other things. Because one thing is, one can chant well, but can one fix the problems of a student is a question. And that is never a guarantee. Because people may themselves chant well, but when it comes to identifying the problem of the student and giving the key to the solution, apparently Ravi has the magic key and he has been able to fix. So that's a huge thing. So very well done. Thanks Raviji. Very well done. Very proud of you. You guys are doing absolutely great magic with the students. Things that I could not do. You know, I was probably able to get them across to a certain level, but then to get them across the finishing line is a tough part of it, which you have shouldered on a one-to-one basis. I can't appreciate it enough. You know, so superb job, Raviji. Very proud of you. Great asset for GuruCool. Thanks a lot, Guruji. Thanks for all the opportunity. I am very proud to be part of this GuruCool. Thank you so much. And all of you, the Shravana Masam has drawn to a close, but that's not an end, right? We have something else coming up. The coming week on September 11th, we have the Lakshya Modaka Homam, massive event. The first time, you know, like Atirudram, right? The first Atirudram I took part was one I was leading. So the first Lakshya Modaka Homam that I'm taking part is one that our team will be performing. So it's kind of unique that way. And following that, the next week after that, we have the Maharudram and Shatachandi as a celebration of World Shakti Day, which is an annual event that we started in 2018 with the Sahasra Suvasini Puja in 2018. 2019, we followed up with the ladies only Shatachandi, the first time in the world. Sahasra Suvasini was the first in Canada. 2019, ladies only Shatachandi was the first in the world, I would say. We then followed up with double Sahasra Chandi. Unfortunately, we could not do the homams because of COVID, but we did in 2020, we finished off spectacularly online, including Koti Archana in place of the homams that we could not do, and it went up superbly. For 2021, now at least the COVID has kind of reduced a little bit, and we have taken upon doing a Maharudram and Shatachandi in the Hindu temple of Dayton in USA. I request all members to come if you're comfortable and are able to attend without any issues, taking the COVID risk into account. We are trying to take all precautions during the event. So those who want to join are most welcome. Please do join, but register and please do join. The show must go on, and it is going on. So there's another exciting announcement that I have to make, but I will make it only when we are absolutely sure. That is for Navratri. For next year, it's going to be huge, possibly an event in California in April, and in April, event in Atlanta. In August, in Croatia. California event will be Atirudram and Sahasra Chandi in 4 days. Atlanta could be anything. Could be a Sahasra Chandi, could be a Shatachandi and Maharudram, I'm not sure. Then in August, in Croatia, Atirudram and Sahasra Chandi. There is one more exciting news, but things are under discussion. The point is, all this is possible only because of your learning. What is happening is truly amazing. It cannot be seen anywhere. Today, we saw 5 ladies chant alone on the mic, who can walk in confidently to any group and chant.
Have you ever seen any other group do the same thing? I've seen enough to know this. Anybody can hide in a group. Solo, no hiding. So this is a different group and we are being recognized. People are watching and they're reaching out. So one such very orthodox group has reached out to us. I can't believe this. Ultra-orthodox group has reached out to us for an event. So discussions are on. I don't know what will happen. Let's keep our fingers crossed. But nobody's going to reach out unless they know and have heard and are convinced. All because of you guys. Thank you so much. May the blessings of Shiva Shakti be always upon all of you. Take care. Stay safe. All the hard work you're doing is making a huge change. There's no doubt about it. Well done. Keep up the good work. Till next time. Namaskaram. Har Har Mahadev. Om Namah Shivaya. Thanks a lot. Thank you so much. Thank you, Guruji. Thank you, Guruji. Thank you so much. Thank you, Guruji. Thank you, Guruji. Thank you, Guruji. Thank you very much, Guruji. Thank you. Thank you. Take care. All the best. Stay safe. Thank you, Guruji. Thank you. Thank you.